नापि वैशिष्ट्यविषयकज्ञानत्वम् अत्र विशिष्टज्ञानत्वं नाम वैशिष्ट्यविषयकज्ञानत्वं विशिष्टज्ञानत्वम् इति चेत् तर्हि तथा सति गौरिति विकल्पे अयं गौः इत्याकारके सविकल्पके ज्ञाने वैशिष्ट्यं विशेषणम् इत्याकारकं यत् निर्विकल्पकरूपज्ञानम् अत्र विशेषणविषयकज्ञानमेव किल निर्विकल्पकम् अतः वैशिष्ट्यविषयकज्ञाने सविकल्पके वैशिष्ट्यं विशेषणम् इत्याकारकं यत् आलोचनं नाम निर्विकल्पकज्ञानं तस्यापि वैशिष्ट्यविषयकत्वेन विशिष्टज्ञानत्वं भवेत्। तर्हि तस्मिन्नपि विशिष्टज्ञाने वैशिष्ट्यस्य विषयत्वात् तदपि तस्यापि वैशिष्ट्यं पूर्वं वैशिष्ट्यं विशेषणमिति ज्ञानं कारणमिति वक्तव्यं तथा सति अनवस्थाख्यादोषः जायते। तर्हि मास्तु विशिष्टज्ञानत्वं नाम सप्रकारकज्ञानत्वं प्रकारतानिरूपकज्ञानत्वं प्रकारतानु नाम विषयताविशेषः एवञ्च प्रकारताख्य विषयताविशेषनिरूपकं ज्ञानं विशिष्टज्ञानम् इति भवतु इति चेत् तदपि वक्तुं न शक्यते ज्ञानविषयस्वरूपातिरिक्तायाः विषयतायाः अभावात्। अत्र विषयता नाम कश्चन पदार्थे एव नास्ति। ज्ञानं विषयः यदपेक्षया अतिरिक्ता विषयतैव नास्ति इति कृत्वा विषयताविशेषरूपप्रकारविशिष्टं ज्ञानं विशिष्टज्ञानं विषयताविशेषरूपप्रकारतानिरूपकं ज्ञानं विशिष्टज्ञानमिति वक्तुं न शक्यते विषयताया एव अभावात्। तर्हि एवं भवतु सप्रकारकत्वं नाम विशेषणज्ञानजन्यत्वं विशिष्टज्ञानत्वम् इत्यत्र सप्रकारकज्ञानत्वं हेतुः सप्रकारकज्ञानत्वं नाम विशेषणज्ञानजन्यज्ञानत्वम् इत्यस्तु इति चेत् तथा च यद्विशेषणज्ञानजन्यं यत् स एव तत्र प्रकारः। इदानीम् अयं गौः इत्यत्र विशेषणं गोत्वं गोत्वज्ञानजन्यं यत् अयं गौः इति ज्ञानं स एव तत्र प्रकारः। गोत्वज्ञानजन्ये ज्ञाने गोत्वं प्रकारः एवञ्च यद्धर्मज्ञानजन्यं यज्ञानं सधर्मः तत्र प्रकारः इत्युच्यते इति चेत् तत्राह गौरिति विकल्पे तस्यैव साध्यत्वात् इदानीं किमासीत् विशेषणज्ञानजन्यं ज्ञानं सप्रकारकज्ञानम् इति आसीत्। इदानीं साध्यमपि विशेषणज्ञानजन्यत्वमेव साध्यं। गौरिति ज्ञानं विशिष्टज्ञानजन्यं गौरिति विशिष्टप्रत्यक्षं विशेषणज्ञानजन्यम् इति विशेषणज्ञानजन्यत्वं साध्यं। हेतुः विशिष्टज्ञानत्वं। विशिष्टज्ञानत्वं नाम किमिति चेत् सप्रकारकज्ञानत्वमित्युक्तं। तत्र सप्रकारकज्ञानजन्यत्वं ज्ञानत्वं नाम प्रकारतानिरूपकज्ञानत्वं तत्र प्रकारताख्यपदार्थे एव नास्ति इति भवता दूषितं। तद्वारणार्थं भवता किमुच्यते विशेषणज्ञानजन्यत्वमेव विशिष्टज्ञानत्वं। तर्हि किमासीत् साध्यहेतोः ऐक्यं विशेषणज्ञानजन्यत्वमेव साध्यं विशिष्टज्ञानत्वमित्यस्यापि विशेषणज्ञानजन्यत्वमित्यर्थश्चेत् विशिष्टज्ञानत्वरूपहेतुरपि विशेषणज्ञानजन्यत्वरूपः इति साध्यहेतोः ऐक्यात्। साध्यहेतोरैक्ये च साध्याविशिष्टः साध्याविशिष्टत्वमिति कश्चन हेत्वाभासः। यत्र साध्यहेतोः ऐक्यं भवति तत्र साध्यं यथा अप्रसिद्धं तथा हेतुरपि अप्रसिद्ध एव भवति। सामान्यतः अनुमाने हेतोः प्रसिद्धिरावश्यकी। प्रसिद्धेन हेतुना अप्रसिद्धं साध्यते। एवं साध्यं हेतुस्य यदि एकमेव भवति तर्हि हेतोरपि असिद्धिरेव वर्तते। अतः असिद्धिर्नाम दोषो जायते। किञ्च विशेषणज्ञानजन्यत्वं विशिष्टज्ञानत्वमित्युक्ते उच्यते चेत्
ईश्वरस्य विशिष्टज्ञानमस्ति वा न वा? अयं गौः अयं घटः इत्याकारज्ञानम् ईश्वरस्य वर्तते। गोत्वविशिष्टगोविषयकज्ञानं घटत्वविशिष्टघटविषयकज्ञानं च ईश्वरस्य वर्तते। तत् विशेषणज्ञानजन्यं न भवति। कुतः ईश्वरज्ञानं नित्यमिति अङ्गीक्रियते। ईश्वरोऽपि नित्यः, ईश्वरस्य ज्ञानमपि नित्यम्। अतः नित्ये ईश्वरज्ञाने विशेषणज्ञानजन्यत्वरूप हेतुभावात् तस्य सविकल्पकत्वं न स्यात्। ईश्वरज्ञानं सविकल्पकम्। अतः तदेव ईश्वरज्ञानस्य निष्प्रकारकत्वापाताच्च नापि अतद्व्यावृत्तिविषयत्वं विशिष्टज्ञानत्वम् अतद्व्यावृत्तिविषयकत्वं विशिष्टज्ञानत्वमित्यर्थः। अयं गौरिति ज्ञानं विशिष्टज्ञानमित्युक्ते अतत् नाम गवापेक्षया भिन्नः यः पदार्थः तद्व्यावृत्तः अयमित्यर्थः। एवञ्च तद्भिन्नव्यावृत्तिः भासते। अयं गौः इत्यत्र गोभिन्नपदार्थापेक्षया भेदः गविभासते। एवञ्च अतद्व्यावृत्तिविषयकत्वं विशिष्टज्ञानत्वम् इति भवतु इति चेत् तर्हि अपोहवादिन्द्रासेन बौद्धाः वदन्ति तर्हि विशेषणं नाम पृथक् कश्चन पदार्थो नास्ति, अतद्व्यावृत्तिरेव विशेषणमिति तैः अङ्गीक्रियते। भवता तु अपोहवादो निरस्तः, बौद्धमतं निरस्तम्। एवञ्च बौद्धमत निरासकेन भवता अतद्व्यावृत्तिविषयकत्वं वक्तुं न शक्यते। गौरितिविकल्पे तथा तु असिद्धेः। नापि अतद्व्यावृत्तिबोधजनकत्वं तत् भवतु नाम बौद्धास्तावत् विशेषणमिति पृथक् नास्ति, अतद्व्यावृत्तिरेव विशेषणमिति वदन्ति। अतः अतद्व्यावृत्तिविषयकत्वं मास्तु नाम अतद्व्यावृत्तिबोधजनकत्वं। गौः गोभिन्नापेक्षया व्यावृत्ता इत्याकारकज्ञानं जनयति गोत्वम्। एवञ्च अतद्व्यावृत्तिबोधजनकत्वमेव अतद्व्यावृत्तिविषयकत्वम् इत्यस्तु इति चेत् आलोचनव्यावृत्त अनुगतरूपमन्त्रेण अतद्व्यावृत्तिबोधजनकत्वस्य ग्रहीतुम् आवश्यक्यत्वात्। आलोचनं नाम निर्विकल्पकज्ञानं। निर्विकल्पकज्ञाने अविद्यमानं अनुगतं रूपं विना अतद्व्यावृत्तिबोधजनकत्वं न ग्रहीतुं शक्यते। अस्य अभिप्रायः सविकल्पकज्ञानमेव अतद्व्यावृत्तिबोधं जनयति, निर्विकल्पकज्ञानं तु अतद्व्यावृत्तिबोधं न जनयति। एवञ्च अतद्व्यावृत्तिबोधजनकत्वं निर्विकल्पकात् व्यावृत्तं सविकल्पके वर्तते इत्युक्ते अत्र निर्विकल्पकव्यावृत्तं सविकल्पकेषु सर्वेषु विद्यमानं अनुगतं धर्मं विना अतद्व्यावृत्तिबोधजनकत्वं न ग्रहीतुं शक्यते। यथा वा घटेतरव्यावृत्तिबोधजनकत्वं घटत्वरूपधर्मसद्भावात् भवति। यथा घटे घटत्वमस्ति, अन्येषु अविद्यमानं घटत्वमस्ति, अतः अतद्व्यावृत्तिबोधं जनयति। तद्वत् निर्विकल्पकज्ञाने अविद्यमानम् अतद्व्यावृत्तिबोधजनकत्वं सविकल्पकस्य वक्तव्यं चेत् निर्विकल्पके अविद्यमानः सविकल्पकेषु सर्वेषु अनुगतस्य कश्चित् धर्मः आवश्यकः। तादृशधर्ममन्त्रेण अतद्व्यावृत्तिबोधजनकत्वं सविकल्पके ग्रहीतुं न शक्यते। न च एवञ्च सः धर्मः स्वीक्रियते चेत् तादृशधर्मविषयकत्वमेव सविकल्पकत्वम् इत्युच्यताम्। किमर्थम् अतद्व्यावृत्तिबोधजनकत्वम् इत्यादिकं। न च गौरिति ज्ञानम् एतदन्य सविकल्पकान्य ज्ञानभिन्नं प्रमेयत्वात्। इतः परं निर्विकल्पकज्ञानसाधनार्थं पूर्वोक्तम् अनुमानम् एतावता दूषितं। गौरिति विकल्पः विशिष्टज्ञानजन्यः, तत्र विशिष्टज्ञानत्वात् विशेषणज्ञानजन्यः विशिष्टज्ञानत्वात् इति पूर्वोक्तम् अनुमानम् एतावता दूषितम्। इतः परं निर्विकल्पकसाधकतया अन्यदनुमानं
आशङ्क्य तदपि अनुमानं दूषयितुम् आरभते। इदं निर्विकल्पकसाधकम् अनुमानं तावदेवं भवति। गौरिति ज्ञानम् अयं गौः इति यद् ज्ञानमस्ति तत् अयं पक्षः एतदन्य सविकल्पकान्य ज्ञानभिन्नं प्रमेयत्वात्। एतदन्य नाम अयं गौः इति ज्ञानापेक्षया अन्यत् एवं सविकल्पकात् अन्यच्च यज्ञानं तद्भिन्नमित्यर्थः। इदानीम् अत्र आलोचनीयम् एतदन्य इत्युक्ते एतज्ज्ञानान्य सविकल्पकान्यम् एतज्ज्ञानान्यं यत् सविकल्पकं तदन्यत् किमित्युक्ते एतदेव अयं गौः इति ज्ञानं सविकल्पकम्। इदानीम् एतादृश अयं गौः इत्याकारकज्ञानात् अन्यत् यत् सविकल्पकं ज्ञानं तदन्यत् इदमेव भवति अथवा निर्विकल्पकं वा भवेत्। निर्विकल्पकं तु सविकल्पकात् भिन्नं। यद्यपि इदं ज्ञानम् अयं गौः इति ज्ञानं सविकल्पकं तथापि एतदन्यसविकल्पकं न भवति इदम्। अतः एतदन्यसविकल्पकात् अन्यत् एतज्ज्ञानं वा भवेत् निर्विकल्पकज्ञानं वा भवेत्। तद्भिन्नत्वम् अत्र साध्यते चेत् तत्र एतज्ज्ञानभिन्नत्वं तु बाधितम्। अतः अर्थात् निर्विकल्पकभिन्नत्वमेव सिद्ध्यति। निर्विकल्पकज्ञानं यदि न स्यात् निर्विकल्पकभिन्नत्वम् अत्र साधयितुं न शक्यते। अतः अनेन अनुमानेन निर्विकल्पकं सिद्ध्यति इति शङ्कितुः आशयः। न च गौरिति ज्ञानम् एतदन्यसविकल्पकान्यज्ञानभिन्नं प्रमेयत्वात् इति एकमनुमानं। यद्वा चक्षुः चाक्षुषसविकल्पकज्ञानातिरिक्तज्ञानजनकम् इन्द्रियत्वात् इति सिद्धिः। यथा वा चक्षुरिन्द्रियं किं करोति सविकल्पकज्ञानं जनयति। यथा सविकल्पकज्ञानं जनयति चाक्षुषसविकल्पकज्ञानं जनयति तथा ज्ञान अतिरिक्तज्ञानमपि जनयति इन्द्रियत्वात्। इदानीम् इन्द्रियत्वं त्वगिन्द्रिये वर्तते। त्वगिन्द्रियं किं करोति चाक्षुषसविकल्पकज्ञान अतिरिक्तं त्वाचप्रत्यक्षं जनयति। त्वगिन्द्रियं चाक्षुषसविकल्पकज्ञानातिरिक्तं त्वाचप्रत्यक्षं जनयति। इन्द्रियत्वं च तत्र वर्तते। तद्वत् चक्षुषः अपि इन्द्रियत्वात् इदमपि चाक्षुषसविकल्पकज्ञान अतिरिक्तज्ञानजनकं। चाक्षुषसविकल्पक अतिरिक्तज्ञानं तु निर्विकल्पकमेव भवति। अतः निर्विकल्पकमादाय अतिरिक्तज्ञानजनकत्वरूपसाध्यम् उपपादनीयमिति अनेन अनुमानेन निर्विकल्पकज्ञानसिद्धिः प्रत्यक्षसिद्धिः इति। एवञ्च एतादृश अनुमानद्वयेन निर्विकल्पकं सिद्ध्यतु इति शङ्का। तत् समाधानम् अप्रयोजकत्वात्। इदानीं प्रमेयत्वं यत्र यत्र अस्ति प्रमेयत्वं किल हेतुः प्रमेयत्वं यत्र यत्र अस्ति तत्र तत्र एतदन्यसविकल्पकानि ज्ञानभिन्नत्वम् अस्ति इति को निर्बन्धः। एतदन्यसविकल्पकान्य ज्ञानभिन्नत्वम् अस्तु प्रमेयत्वं मास्तु इति शङ्कायां तत्र अनुकूलतर्कः नैव भवितुमर्हति। साध्यहेतोः व्याप्तिप्रयोजकः तर्कः अत्र नास्ति इति कृत्वा अयं हेतुः अप्रयोजकः। हेतुरस्तु साध्यं मास्तु इति शङ्कायां तादृशशङ्कानिवर्तकः तर्कः अत्र नास्ति इति कृत्वा अयं हेतुरप्रयोजकः इत्युच्यते। किञ्च उभयत्र सविकल्पकपदानन्तरं निर्विकल्पादिपदप्रक्षेपेण तृतीयादिज्ञानसिद्धिप्रसङ्गः। एवम् अनुमानम् उच्यते चेत् निर्विकल्पकं सविकल्पकमिति प्रत्यक्षद्वयमेव वर्तते। एतदपेक्षयापि तृतीयं किञ्चित् प्रत्यक्षं भवतु तदपि साधयितुं शक्यते। अत्रैव अनुमाने निर्विकल्पकपदमपि संयोजयित्वा गौरिति ज्ञानम् एतदन्य सविकल्पकान्य निर्विकल्पकान्य ज्ञानभिन्नं
इति निर्विकल्पकपदं प्रक्षिप्य सविकल्पकनिर्विकल्पक अतिरिक्त तृतीयप्रत्यक्षमपि किञ्चित् सिद्ध्येते। अतः एतादृशानि अनुमानानि इष्टसाधकानि न भवन्ति। एतावता किमासीत्? निर्विकल्पकज्ञाने प्रत्यक्षमपि न प्रमाणं, निर्विकल्पकस्य अतीन्द्रियत्वात्, अनुमानमपि न प्रमाणं पूर्वोक्त अनुमानानां दूषितत्वात्, अतः निर्विकल्पकम् अप्रमाणकम् इति पूर्वपक्षः एतावत्पर्यन्तम्। इदानीं नैयायिकः स्वमतेन निर्विकल्पकं साधयति। अत्रोच्यते इत्यादिना सिद्धान्तः। प्राथमिकं गौरिति प्रत्यक्षं ज्ञानं जन्यविशेषणज्ञानजन्यं जन्यविशिष्टज्ञानत्वात् अनुमितिवत्। अत्र जन्यविशिष्टज्ञानत्वं हेतुः, जन्यविशेषणज्ञानजन्यत्वं साध्यं। कुत्र साध्यते? अयङ्गौः इति प्रत्यक्षे, तत्रापि प्राथमिकप्रत्यक्षे। यस्य पुरुषस्य जननानन्तरम् इदं प्रथमतया गौः इति प्रत्यक्षं जायते। इतः पूर्वं गान् न दृष्टवान्, कश्चित् बालकः वा भवतु नाम। इदं प्रथमतया जातस्य यस्य अयङ्गौः इति प्रत्यक्षं जायते, तत् प्रत्यक्षं जन्यविशेषणज्ञानजन्यं, जन्यं यत् विशेषणज्ञानं तज्जन्यमित्यर्थः। अत्र विशेषणं गोत्वं, गोत्वविषयकं यज्ञानं तत् नूतनतया जायते। अस्य गौरिति प्रत्यक्षात् पूर्वं गोत्वरूपविशेषणज्ञानं प्रथमतः जायते, तदनन्तरमेव गौः इति विशिष्टप्रत्यक्षं जायते। कुतः? जन्यविशिष्टज्ञानत्वात् अनुमितिवत्। यथा परतोऽन्यमानित्यनुमितिः व्याप्तिज्ञानजन्यं विशिष्टज्ञानं, तत् हेतुज्ञानजन्यं किल अनुमितिः। अत्र व्याप्तिविशिष्ट हेतुविषयकपरामर्शरूपज्ञानात्, परामर्शापि जन्य एव, अतः जन्यपरामर्शज्ञानात् यथा वा परतोऽन्यमानिति विशिष्टानुमितिर्जायते, तद्वत् अयङ्गौरिति प्राथमिकं विशिष्टप्रत्यक्षमपि जन्याद्विशेषणज्ञानात् जन्यते। तादृशं जन्यं विशेषणज्ञानमेव निर्विकल्पकप्रत्यक्षमित्युच्यते। न च स्मरणं तत्र सम्भवति। निर्विकल्पकप्रत्यक्षं मास्तु विशेषणस्मरणं, स्मरणादेव अयङ्गौः इति प्राथमिकप्रत्यक्षं जायतामिति चेत् स्मरणं न भवति। कुतः? अयम् इदं प्रथमतया गां पश्यति, इतः पूर्वं तस्य गोत्व अनुभवः नासीत्, अतः स्मरणं तत्र विशेषणस्मरणं न सम्भवति। तज्जन्मनि तेन गोत्वस्य अननुभवात्। अथ यथा कालस्य यथा बालस्य आद्यप्रवृत्तिबलात् प्राग्भवीयसंस्कारात् व्याप्तिस्मरणं, तथा इहापि जन्मान्तरीयसंस्कारात् गोत्वस्मरणमस्तु। पृच्छ्यते, अस्मिन् जन्मनि इदं प्रथमतया गामयं पश्यति, सत्यमेव पूर्वजन्मनि गां दृष्टवान् किल, तज्जन्यसंस्कारवशात् गोत्वं स्मरति। इदानीं गोत्वस्मरणात् गौः इति विशिष्टप्रत्यक्षं जायतां। गोत्वनिर्विकल्पकप्रत्यक्षं कुतः इति, तत्र उदाहरणं बालः, शिशुः, सद्यो जातः शिशुः, तस्य स्तन्यपाने प्रवृत्तिर्जायते। प्रवृत्तिं प्रति इष्टसाधनता ज्ञानं कारणं। स्तन्यपानम् इष्टसाधनम् इति ज्ञानं यदि स्यात् तदेव बालस्य तत्र प्रवृत्तिर्भवेत्। परन्तु इतः पूर्वं स्तन्यपानं नासीत् तस्य शिशोः, अतः इतः पूर्वं स्तन्यपानस्य अजातत्वात् इदम् इष्टसाधनमिति ज्ञानं नास्ति। अतः कथं तत्र प्रवृत्तिः इति शङ्कायां जन्मान्तरे स्तन्यपानं कृतवान् अयं बालः, तादृश अनुभवजन्यसंस्कारवशात् स्तन्यपानम् इष्टसाधनमिति स्मरति, तद्बलात् प्रवृत्तिः इति वक्तव्यं। तद्वत् प्रकृतेपि जन्मान्तरे गोत्वानुभवः आसीत्, तज्जन्यसंस्कारवशात् गोत्वं स्मरति, अनन्तरं गौः इति विशिष्टप्रत्यक्षं जायते इति भवतु इति चेत् तत्र वदति। तथा इहापि जन्मान्तरीयसंस्कारात् गोत्वस्मरणमस्तु प्राथमिकविशिष्टज्ञानबलात् इति चेत्
तत्र वैलक्षण्यमस्ति। दृष्टान्ते तावत् जीवन अदृष्टं संस्कार उद्बोधकं। यदि बालः सद्यो जातः शिशुः स्तन्यपानं न कुर्यात् न जीवेत्, सः जीवति। सः जीवनप्रयोजनं किञ्चित् अदृष्टं किं करोति, संस्कारम् उद्बोधयति, स्मारयति च, इष्टसाधनत्वं स्मारयति। तद्वत् अस्य विषयस्मरणाभावे जीवनं न भवति वा? अयं गौः इति यः प्रथमतः गां पश्यति तस्य गोत्वस्मरणं न भवति चेत् जीवनं न भवति इति वक्तुं न शक्यते किल। अतः जीवनादृष्टादिरूप उद्बोधकाभावात् अत्र तु संस्कारस्य उद्बोधः स्मरणमिति वक्तुं न शक्यते। इह तु न विलक्षणम् उद्बोधकमस्ति। अतः गोत्व असन्निकर्षेऽपि गोत्वस्मरणप्रसङ्गः। किञ्च तत्र उद्बोधकवशात् स्मरणं भवति चेत् गोत्वेन साकम् इन्द्रियसन्निकर्षं विनापि स्मरणं भवति, तथा न भवति किल। अतः इन्द्रियसन्निकर्षोऽपि अपेक्षितो वर्तते। य एव गोत्वेन्द्रियसन्निकर्षः तव निर्विकल्पके हेतुः स एव संस्कारोद्बोधक इति चेत् भवतु गोत्वनिर्विकल्पकं प्रति गोत्वेन साकम् इन्द्रियसन्निकर्षः कारणमिति भवता उच्यते किल। स एव सन्निकर्षः संस्कारस्य उद्बोधको भवतु इति चेत् तर्हि अत्र कारणभावात् गोत्वेन्द्रियसन्निकर्षात् गोत्व अनुभवः एव स्यात् स्मरणसामग्रीतः अनुभवसामग्र्याः बलवत्वात्। इदानीं किमागतं, गोत्वेन्द्रियसन्निकर्षात् जन्मान्तरीय अनुभवजन्यसंस्कारस्य उद्बोधो भवति, तेन च गोत्वस्मरणं भवति। तदनन्तरम् अयं गौः इति विशिष्टप्रत्यक्षं जायते इति वक्तव्यम्। अत्र गोत्वेन्द्रियसन्निकर्षः संस्कारोद्बोधको वा अनुभवजनको वा इति विचारे क्रियमाणे संस्कारजनकत्वाङ्गीकारे स्मरणसामग्री भवेत्। स्मरणसामग्री अपेक्षया अनुभवसामग्री बलवती। अत्र तु अनुभवसामग्री इन्द्रियसन्निकर्षः। अतः इन्द्रियसन्निकर्षरूप अनुभवसामग्र्याः बलवत्वात् अयम् इन्द्रियसन्निकर्षः गोत्व अनुभवमेव जनयेत्, न तु गोत्वस्मरणं। तथा च किमागतमिति चेत् प्रथमतः गोत्वानुभवः, तदनन्तरं गोत्वविशिष्टप्रत्यक्षम् इति वक्तव्यम्। अयञ्च गोत्वानुभवः न विशिष्टज्ञानं। तथा चेत् तादृशविशिष्टज्ञानं प्रति पुनः विषयज्ञानस्य कारणत्वमिति अनवस्था भवेत्। न तद्विशिष्टज्ञानं पूर्वं विषयज्ञानाभावादिति अर्थात् निर्विकल्पकम्। एवञ्च एतस्मिन् जन्मनि आद्यगौः इति प्रत्यक्षं प्रति विषयज्ञानस्य कारणत्वात् तच्च कारणं निर्विकल्पकम् अनुभवात्मकं ज्ञानम् इति अवश्यम् अङ्गीकरणीयम्। अत एव न तत्र ज्ञानत्वेन विशिष्टज्ञानत्वानुमानं कारणबाधेन बाधात्। एवञ्च इदमपि ज्ञानं विषयज्ञानमपि विशिष्टज्ञानमिति न अनुमातुं शक्यते। कुतः? ततः पूर्वं विषयज्ञानान्तराभावात्। इति च अनुभवसामग्रीतः स्मरणं तदा नित्यानां वैदिकार्थानां च स्मरणं स्यात्, न तु अनुभवः। एवञ्च इन्द्रियसन्निकर्षः यदि स्मरणजनकः भवेत् तर्हि यत्र यत्र इन्द्रियसन्निकर्षः वर्तते तत्र सर्वत्र अनुभवसामग्री अपेक्षया स्मरणसामग्री यदि बलवती स्यात् तर्हि यत्र यत्र स्मरणं जायते तत्र यत्र अनुभवः जायते तत्र स्मरणमेव भवेत्। यथा वेदात् नित्येभ्यः वेदेभ्यः नित्यानां वैदिकार्थानां स्मरणं जायते वा अनुभवो जायते वा? इदानीं वेदवाक्यश्रवणानन्तरं वेदार्थविषयकः अनुभवः शाब्दबोधात्मकः अनुभवः जायते। तत्र उद्बोधवशात् स्मरणमेव यदि अङ्गीक्रियते, अनुभवसामग्री एव स्मरणमेव जनयतु इति यदि अङ्गीक्रियते तर्हि
वेदाज्जायमान अनुभवं प्रति या सामग्री सा सामग्री वेदार्थविषयकस्मरणमेव जनयति। तथा च कदापि वेदार्थ अनुभवो न स्यात्। एवञ्च अनुभवसामग्री सत्त्वे अनुभवः एव जायते इति वक्तव्यम्। प्रकृते च विशेषणेन गोत्वेन साकं प्रत्यक्षस्य सामग्री सन्निकर्षः वर्तते इति प्रथमतः गोत्वरूपविशेषणज्ञानं, तदनन्तरं गोत्वविशिष्टगोज्ञानम् इति अङ्गीकर्तव्यम्। न च गोत्वज्ञानं गोत्वज्ञानजन्यं जन्यज्ञानजन्यं जन्यविशेषणज्ञानजन्यं च इति अन्यत्र दर्शनात् प्रथमन्न गोत्वानुभवः इति वाच्यम्। प्रथमतः गोत्वज्ञानम् अनन्तरं गोत्वविशिष्टज्ञानमिति वक्तुं न शक्यते। इदानीं सविकल्पकं वर्तते किल, सविकल्पमपि गोत्वज्ञानमेव, निर्विकल्पकमपि गोत्वज्ञानम्। इदानीं सविकल्पकरूपे गोत्वज्ञाने जन्यज्ञानजन्यत्वम् अस्ति। सविकल्पकरूपगोत्वज्ञाने नाम सविकल्पके गोत्वं गौः उभयं भासते, निर्विकल्पकजन्यत्वं तत्र वर्तते। इदानीं निर्विकल्पकमपि गोत्वज्ञानमेव। सविकल्पकस्य यथा वा गोत्वज्ञानजन्यत्वम् अस्ति, तथा निर्विकल्पकस्य गोत्वज्ञानस्यापि गोत्वज्ञानजन्यत्वम् आवश्यकम्। एवञ्च प्रथमतः गोत्वानुभवः इति वक्तुं न शक्यते, ततः पूर्वमपि किञ्चित् गोत्वज्ञानम् आवश्यकं भवति इति शङ्का। इदम् अनुमानमेव न समीचीनमित्याह। गोत्वज्ञानं गोत्वज्ञानजन्यम् इति उच्यते किल, अत्र कार्यमपि गोत्वज्ञानमेव कारणमपि गोत्वज्ञानमेव। गोत्वज्ञानजन्यं गोत्वज्ञानम् इत्युक्ते गोत्वज्ञानमेव कारणं गोत्वज्ञानमेव कार्यं। कारणतावच्छेदकं गोत्वज्ञानत्वं, कार्यतावच्छेदकमपि गोत्वज्ञानत्वमेव। तर्हि एकस्यैव धर्मस्य कारणतावच्छेदकत्वं कार्यतावच्छेदकत्वं च न सम्भवति इति एतादृश अनुमानमेव दुष्टं। किञ्च गोत्वज्ञानं गोत्वज्ञानजन्यमित्यङ्गीकारे गोत्वज्ञानं सविकल्पकं, तत् गोत्वज्ञानरूपनिर्विकल्पकात् जायते। तदपि गोत्वज्ञानत्वात् गोत्वज्ञानान्तरेण जायते इत्युक्ते अनवस्थापि प्रसज्यते। ननु गौरित्यत्र गोत्ववैशिष्ट्यं गविभासते, तथा च तद्विषयकं ज्ञानं स्यात्, तच्च निर्विकल्पकम् इति चेत् तत्र वदति निर्विकल्पकं नाम गौः इति वर्तते किल। गौरिति ज्ञाने गोत्ववैशिष्ट्यं भासते न वा गवि। गौः गोत्वविशिष्टा इति किल अर्थः। यथा गोत्वं भासते तथा गोत्ववैशिष्ट्यमपि भासते गवि। एवञ्च गोत्ववैशिष्ट्यविषयकं ज्ञानं गौरिति ज्ञानमिति वक्तव्यम्। एवञ्च गौरित्यत्र गोत्ववैशिष्ट्यं गविभासते, तथा च तद्विषयकं ज्ञानं स्यात्, गोत्ववैशिष्ट्यविषयकं ज्ञानं भवति। गोत्ववैशिष्ट्यमपि विशेषणमेव, अतः गोत्वं यथा विशेषणं तथा गोत्ववैशिष्ट्यमपि विशेषणमेव। विशेषणविषयकज्ञानं किल निर्विकल्पकं, तथा च गोत्ववैशिष्ट्यज्ञानमपि निर्विकल्पकं भवतु इति चेत् तत्र वदति गौरित्यत्र गोत्वमेव भासते, गोत्वमेव विशेषणं, न तु गोत्ववैशिष्ट्यं विशेषणं। वैशिष्ट्यं तु सम्बन्धः, गोः गोत्वस्य च वैशिष्ट्यं सम्बन्धः सः, सम्बन्धस्तु विशेषणमिति नोच्यते। गोत्वमेव विशेषणं तत्र भवति इति। ननु तथाभूतविशेषणीधीजन्य विशिष्टज्ञाने विशेषणं स्वधर्मविशिष्टं कथं भासेत। पूर्वं तस्य अनवगमात् अवगमेव तस्यापि विशेषणान्तरवतः विशेषणमिति अनवस्थेति चेन्न। इदानीं काचन शङ्का भवति,
अयं गौः इति ज्ञानं सविकल्पकम्। इदं ज्ञानं गोत्वविशिष्टगोव्यक्तिं विषयीकरोति। अत्र गोत्वविशिष्टगो गां यदा विषयीकरोति गोत्वे गोत्वत्वं विशेषणं भवति किल। दण्डीपुरुषः इत्यत्र दण्डविशिष्टः पुरुषः भासते, दण्डे दण्डत्वं भासते। एवञ्च दण्डत्वविशिष्टः दण्डः यथा पुरुषे विशेषणतया भासते तथा अयं गौः इति ज्ञानेपि गोव्यक्तौ गोत्वत्वविशिष्टं गोत्वं विशेषणतया भासते इति वक्तव्यम्। तथाभूतविशेषणधीजन्यविशिष्टज्ञाने नाम गोत्वरूपविशेषणज्ञानजन्ये अयं गौः इति विशिष्टज्ञाने विशेषणं यद् गोत्वं तद् स्वधर्मविशिष्टं गोत्वत्वविशिष्टं भासते इति वक्तव्यं। परन्तु तत् भवितुं नार्हति। यथा गोत्वविशिष्टगोबुद्धिः तथा गोत्वत्वविशिष्टगोत्वबुद्धिः इति वक्तव्यं। तत्र गोत्वत्वं विशेषणं विशिष्टबुद्धौ विशेषणज्ञानस्य कारणत्वात् पूर्वं गोत्वत्वज्ञानम् आवश्यकं। गोत्वत्वज्ञानं तु नास्ति पूर्वम्। अतः गोत्वत्वज्ञानं विना गोत्वत्वविशिष्टं गोत्वमिति ज्ञानं न भवति। गोत्वज्ञानाभावे गोत्वविशिष्टगोज्ञानमपि न भवति इति शङ्का। तदेव स्वधर्मविशिष्टं कथं भासेत, पूर्वं तस्य अनवगमात् गोत्वत्वविशिष्टं न भासितुमर्हति। यदि गोत्वत्वं पूर्वम् अवगम्यते तर्हि गोत्वत्वमपि गोत्वत्वविशिष्टमिति वक्तव्यं। तर्हि विशेषणान्तरवतः विशेषणमिति अनवस्था स्यात् इति चेत् न। गौरिति विशिष्टज्ञाने विशिष्टस्य गोत्वस्य अभानात् भवतां भ्रमः। अत्र अयं गौः इति विशिष्टज्ञाने गौः विशेष्या भवति। तत्र गोत्वं विशेषणतया भासते। गोत्वे गोत्वत्वं न भासते। गोत्वत्वं यदि भासेत तर्हि भवदीयशङ्का भवेत्। तथा च गौरिति विशिष्टज्ञाने शुद्धं गोत्वमेव विशेषणतया भासते, न तु गोत्वत्वविशिष्टं गोत्वं भासते। अतः पूर्वोक्त अनवस्थादिदोषः न भवति। तथा न गोत्वत्वविशिष्टमेव विशेषणतया भासते इति वक्तव्यं। कुतः यद्यद्विशेषणं तत्सर्वं विशेषणान्तरविशिष्टम् इति नियमः। यथा दण्डीपुरुषः इत्यत्र पुरुषे दण्डः विशेषणं, स च दण्डः दण्डत्वविशिष्टो भवति। एवञ्च विशेषणविशिष्टमेव विशेषणम् इति निर्बन्धो वर्तते। गोत्वत्व अविशिष्टं गोत्वं कथं वा विशेषणं भवेत् इति शङ्का। अतः सर्वं विशेषणं विशेषणवदेव विशेषणयुक्तमेव भवति। गोत्वादावपि व्यक्त्यादेर्विशेषणत्वात् गोत्वत्वं गवेतरावर्तित्वे सति निखिलगोवर्तित्वमिति उच्यते। तत्र गोव्यक्तिरेव तत्र गोत्वत्वरूपं भवति। अतः गोत्वादावपि गोव्यक्त्यादेः विशेषणत्वात् इति चेत् अस्तु तथा, किन्तु विशेषणं विशेषणवदेव भासेत इति न नियमः। तत्र गोः गोत्वं विशेषणं गोत्वस्य गोव्यक्तिर्विशेषणम् इति भवति नाम। अथापि विशेषणं यदा भासते तदा विशेषणयुक्तमेव भासते इति निर्बन्धः। विशेषणवत्वेपि विशेषणं विनापि भासितुं शक्यते, न नियमः। अन्यथा एवं यदि विशेषणं विशेषणयुक्तमेव भासते इत्युक्ते सति गविगोत्वं विशेषणं गोत्वे अन्यद्विशेषणं तत्र अन्यद्विशेषणमिति रीत्या अनेकविशेषणपरम्परायाः अयं गौः इति ज्ञाने विषयत्वम् अङ्गीकरणीयं स्यात्। तथा च ज्ञानस्य पर्यवसानमेव न स्यात्। अयं गौः इति ज्ञाने के पदार्थाः विषयाः इति गणयितुमेव न शक्यन्ते। गविगोत्वं विशेषणं तत्र अन्यद्विशेषणं तत्र अन्यद्विशेषणमिति बहुपदार्थविषयकत्वात् इयन्तः पदार्थाः विषयाः इति विषयपर्यवसानमेव न स्यात्। तदेव अन्यथा गौरिति ज्ञाने विशेषण तद्विशेषण अनन्तपरम्पराविषयत्वे विषय अपर्यवसानप्रसङ्गः। एते एव विषयाः इति किञ्चित् पर्यवसानमेव न स्यात्। क्वचिन् निर्विशेषणस्यापि भाने प्रथमतोपि तथा स्यात्
यदि किञ्चिद्विषयणं विषयणं विनापि भासते तर्हि प्रथमतोपि विषयणं विनापि भासते इति उच्यताम्। अयं गौ इत्यत्र गोत्रूपविषयणं किञ्चित् दूरं गत्वा विशेषणं विना विशेषणं भासते इत्यङ्गीकारे प्रथमतः एव गोत्वं विशेषणं विना भासते इत्यङ्गीक्रियताम्। न च विशिष्टज्ञानत्वादित्यत्र हेतोर्व्यर्थविशेषणत्वं पूर्वपक्षिणा उक्तं गौरिति प्राथमिकं विशेषणज्ञानं प्राथमिकं विशिष्टज्ञानं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वादित्यत्र ज्ञानत्वमेव हेतुरस्तु विशिष्टा इति हेतुविशेषणं मास्तु हेतुविशेषणं व्यर्थम् इति पूर्वपक्षिणा उक्तं। तत्र समाधानं वर्तते यत्र विशेषणं विनापि साध्यव्याप्तिः भवेत् हेतु विशेषणं विनापि साध्यव्याप्तिः भवेत् तर्हि हेतुविशेषणं व्यर्थं भवति। विशेषणसहिते एव हेतुः साध्यव्याप्तिर्भवति चेत् तत्र व्यर्थविशेषणत्वमिति दोषो न भवति। येन विशेषणं विना व्याप्तयितुं न शक्यते, विशेषणं विना यत्र साध्यव्याप्तिरेव ग्रहीतुं न शक्यते तद्विशेषणं सार्थकमेव भवति, निरर्थकं न भवति। केवलज्ञानत्वे तु विशेषणज्ञानजन्यत्वरूपसाध्यव्याप्तिः ग्रहीतुं न शक्यते, निर्विकल्पके व्यभिचारादिति पूर्वम् उक्तम्। अतः विशेषणरहिते ज्ञानत्वे व्यभिचारात् साध्यव्याप्तिः ग्रहीतुं न शक्यते इति कृत्वा विशिष्टज्ञानत्वे एव व्याप्तिर्ग्रहीतुं शक्यते। अतः विशिष्टपदं सार्थकमेव। तदेव व्यभिचारवारकस्यापि सार्थकत्वे एतदेव मूलं हेतुविशेषणं सर्वं व्यभिचारवारकं भवेदिति यः नियमः वर्तते तस्यापि अयमेव अभिप्रायः। व्याप्तिग्रह उपयोगविशेषणं सार्थकम् इति। इहापि ज्ञानत्वविशेषणज्ञानजन्यत्वयोः विशेषणं विना व्याप्तिः ग्रहीतुं न शक्यते। इदानीं ज्ञानत्वविशेषणज्ञानजन्यत्वयोः, ज्ञानत्वं हेतुः, विशेषणज्ञानजन्यत्वं साध्यम्, अनयोः व्याप्तिः ज्ञानत्वरूपहेतुः विशिष्टा इति विशेषणं विना ग्रहीतुं न शक्यते इति कृत्वा व्याप्तिग्रह उपयोगित्वात् विशिष्टा इति विशेषणं सार्थकमेव। अनवस्थानात् सामान्यतो व्यभिचारावगमात्। यदि ज्ञानत्वमेव विशेषणज्ञानजन्यत्वव्याप्यं भवेत् तर्हि विशेषणज्ञानेपि ज्ञानत्वमस्ति इति कृत्वा तत्रापि विशेषणज्ञानजन्यत्वं भवेदित्यरीत्या अनवस्था भवेत्। किञ्च निर्विकल्पज्ञाने व्यभिचारस्य भवति। अतः व्यभिचारवारकतया अनवस्थापरिहारकतया च विशिष्टेति विशेषणस्य सार्थक्यमस्ति इति हेतुविशेषणं व्यर्थमिति वक्तुं न शक्यते। तत्र वदति व्यभिचार अवारकत्वेपि व्याप्तिग्रहोपयोगिविशेषणं सार्थकमित्यत्र उदाहरणं प्रदर्शयति। अत एव चक्षुषः तैर्सत्वादिसाधने रूपादिषु मध्ये रूपस्यैव व्यञ्जकत्वादित्यादौ असिद्धिवारकमपि विशेषणं सार्थकम्। तत्र चक्षुरिन्द्रियं तैजसं रूपादिषु मध्ये रूपस्यैव ग्राहकत्वात् इति अनुमानं प्रयुक्तम्। अत्र रूपादिषु मध्ये इति किमर्थं हेतुविशेषणं रूपस्यैव ग्राहकत्वात् इत्येव अस्तु इति चेत् तत्र किं भवेत्, चक्षुः वर्तते किल, चक्षुरिन्द्रिये रूपग्राहकत्वमपि अस्ति, रूपगतरूपत्वजातिग्राहकत्वमपि अस्ति। यो गुणः यदिन्द्रियग्राह्यः तन्निष्ठा जातिरपि तेनैव इन्द्रियेण गृह्यते इति नियमात् चक्षुरिन्द्रिये रूपग्राहकत्वमपि अस्ति, रूपातिरिक्तरूपत्वग्राहकत्वमपि अस्ति। रूपस्यैव ग्राहकत्वादित्युक्ते स्वरूपासिद्धिर्भवेत्। चक्षुषि रूपातिरिक्तरूपत्वग्राहकत्वात् रूपमात्रग्राहकत्वरूपहेतुर्नास्ति इति स्वरूपासिद्धिर्भवेत्। तद्वारणार्थं रूपादिषु मध्ये इति उक्तम्।
रूपरसस्पर्शगन्धेषु मध्ये रूपातिरिक्त अग्राहकत्वे अस्ति रूपग्राहकत्वं हेतुः। रूपत्वं तु एतत् चतुष्टयमध्ये अन्तर्गतं न भवति, अतः स्वरूपासिद्धिर्नास्ति इति उक्तम्। एवञ्च स्वरूपासिद्धिवारकमपि इदं व्यभिचारवारकमेव विषयणं सार्थकमिति नास्ति निर्बन्धः। असिद्धिवारकमपि विषयणं सार्थकमेव, अन्यथा व्याप्तिग्रहः असम्भवात्। तदेव तेन विना रूपस्यैव व्यञ्जकत्वादित्यस्य अप्रसिद्धेः व्याप्तिग्रहात् तादृशहेतोरप्रसिद्ध्या हेतुव्याप्तिग्रहः न सम्भवति इति व्याप्तिग्रहोपयोगविशेषणं सार्थकमेव इति। विशेषणं विनापि यत्र व्याप्तिग्रहः तत्र व्यर्थविशेषणं, यत्र तावत् विशेषणं विनापि हेतुव्याप्तिग्रहः भवति तत्रैव व्यर्थविशेषणत्वं नाम दोषः। यथा नीलधूमत्तु शरीराजन्यत्वादौ। इदानीं पर्वतः वन्यमां धूमात्, नीलधूमादिति कश्चित् प्रयुङ्क्ते इति मन्यतां। धूमः नीलवर्णे एव भवति किल, तत्र नीला इति हेतुविशेषणं व्यर्थं। कुतः केवलधूमेपि साध्यव्याप्तिरस्ति इति कृत्वा विशेषणं विनापि यत्र व्याप्तिर्गृह्यते तत्र विशेषणं व्यर्थं भवति। एवमेव शरीराजन्यत्वात् क्षित्यङ्करादिकं कर्तृजन्यं शरीराजन्यत्वादिति वदति, तत्र शरीररूपविषयणं व्यर्थम्, अजन्यत्वादित्येव वदम्। यत्र यत्र अजन्यत्वं तत्र तत्र कर्तृजन्यत्वं वर्तते। एवञ्च विषयणं विनापि व्याप्तिग्रहः तत्र सम्भवति इति कृत्वा व्यर्थविषयणत्वं दोषः। प्रकृतस्थले तु विषयणज्ञानजन्यं विशिष्टज्ञानत्वादित्यत्र विशिष्टा इति विषयणं यदि अपनीयते तर्हि केवलज्ञानत्वे साध्यव्याप्तिर्ग्रहीतुं न शक्यते। अतः व्याप्तिग्रहो उपयोगित्वात् विशिष्टा इति विषयणं सार्थकमेव भवति। समयः वर्तते किल किञ्चित् भवति। यस्य यत्र यस्सम्बन्धः स एव तत्र तस्य वैशिष्ट्यं, तेन हि तदुपरि काचन शङ्का। विशिष्टज्ञानत्वादिति किल हेतुः। विशिष्टज्ञानत्वं नाम किमिति चेत् वैशिष्ट्यज्ञानत्वं। विशिष्टज्ञानत्वं नाम वैशिष्ट्यविषयकज्ञानत्वं। वैशिष्ट्यविषयकज्ञानत्वम् अप्रसिद्धं। कुतः वैशिष्ट्यमिति पदार्थः सिद्धान्तेन अङ्गीक्रियते। मीमांसकैः वैशिष्ट्यमिति कश्चन पदार्थः समवायवत् वैशिष्ट्यमिति कश्चन पदार्थः अङ्गीक्रियते। तत्र नैयायिकैस्तु वैशिष्ट्यमिति पदार्थो नाङ्गीक्रियते, अतः विशिष्टज्ञानत्वरूपहेतुः असिद्धः। वैशिष्ट्यज्ञानत्वमेव विशिष्टज्ञानत्वं, वैशिष्ट्यं तु पदार्थे एव नास्ति, अतः अयं हेतुरसिद्धः इति शङ्का। तद्वदति अत्र वैशिष्ट्यमिति न पदार्थान्तरम् अस्माभिः नाङ्गीक्रियते, अथापि वैशिष्ट्यं नाम विशेषणस्य सम्बन्धः वैशिष्ट्यं। स तु सम्बन्धस्तु अस्माभिः अङ्गीक्रियते। गोत्ववैशिष्ट्यं गविगोत्वसम्बन्धः अस्ति, गोत्वसमवायो अस्ति। अयं समवायो एव वैशिष्ट्यमित्युच्यते, तत्तु अस्माभिरङ्गीक्रियते इति कृत्वा स्वरूपासिद्धिर्न भवति। यस्य यत्र यस्सम्बन्धः स एव तत्र तस्य वैशिष्ट्यं। गवि गोत्वस्य समवायसम्बन्धः। गवि गोत्वस्य वैशिष्ट्यं नाम गोत्वस्य समवायः। एवमेव भूतले घटस्य संयोगः वर्तते, सः संयोग एव भूतलस्य घटवैशिष्ट्यं नाम, न तु वैशिष्ट्यमिति अतिरिक्तपदार्थः। तेन हि नाम सम्बन्धेन स्व असम्बद्धेभ्यो व्यावृतो बोध्यते। गवि गोत्वसम्बन्धः अस्ति इति कृत्वा गोत्वसम्बन्धरहितेभ्यः घटादिभ्यः गविव्यावृत्तिः बोध्यते। यथा दण्डीपुरुषः इति ज्ञाने दण्डसम्बन्धः पुरुषे अवगतः। अयं पुरुषः दण्डी इत्युक्ते दण्डरहितपुरुषात् भिन्नः अयमिति ज्ञायते। एवञ्च वैशिष्ट्यं न अतिरिक्तपदार्थः, किन्तु विशेषणस्य सम्बन्धः एव वैशिष्ट्यं। स च सम्बन्धः विशेषणसम्बन्धरहितेभ्यः पदार्थेभ्यः विशेष्यं व्यावृत्ततया बोधयति। यथा दण्डीपुरुषः इति ज्ञाने पुरुषे दण्डसम्बन्धः दण्डप्रतियोगिकसंयोगः भासते,
स च संयोगः दण्डरहितात् पुरुषात् एतं पुरुषं व्यावृत्ततया बोधयति। एवमेव गौः इत्याकारकविकल्पे सविकल्पकज्ञाने गवि गोत्वसम्बन्धः भासते, स च गोत्वसम्बन्धरहितमहिषादिभ्यः व्यावृत्तिं बोधयति। तथा च विशिष्टज्ञानत्वं नाम विशेषणसम्बन्धिविशेष्यज्ञानत्वं। विशेषणसम्बन्धयुक्तं यत् विशेष्यं तज्ज्ञानत्वमेव विशिष्टज्ञानत्वम्। एतदेव अतद्व्यावृत्तबोधजनकतावच्छेदकं। विशेष्यापेक्षया यद्भिन्नं तदपेक्षया भिन्नत्वबोधजनकतावच्छेदकधर्मः विशेषणसम्बन्धिविशेष्यविषयकज्ञानत्वमेव। इदमेव च विशिष्टज्ञानत्वमित्युच्यते। तदुपरि काचन शङ्का। ननु दण्डपुरुषसम्बन्धाः इति एकं ज्ञानं, दण्डीपुरुषः इति यथा ज्ञानं तथा दण्डपुरुषसम्बन्धाः इति ज्ञानम्। अत्र दण्डः पुरुषः सम्बन्धः इति तृतीयं भासते। अत्र पुरुषसम्बन्धाः इत्यत्र दण्डपुरुषसम्बन्धाः इत्यत्र दण्डसम्बन्धः पुरुषे ज्ञायते। सम्बन्धो नाम दण्डसम्बन्धः एव। दण्डसम्बन्धः पुरुषे अवगतः इति अदण्डव्यावृत्तपुरुषबोधः अत्रापि भवतु। यथा दण्डीपुरुषः इति ज्ञानात् अदण्डपुरुषव्यावृत्तिः बोध्यते, तथा दण्डपुरुषसम्बन्धः इति ज्ञानादपि अदण्डव्यावृत्तपुरुषबोधः भवेत्। कुतः? पुरुषे दण्डसम्बन्धस्य अवगमात् इति शङ्का। भवत्येव इति समाधानं। दण्डसम्बन्ध एव पुरुषे दण्डज्ञानं विना न ज्ञायते इति ब्रूमः। पुरुषे दण्डसम्बन्धः दण्डज्ञानं विना न ज्ञायते। एवञ्च यदि दण्डज्ञानेन दण्डसम्बन्धः ज्ञायते तदा पुरुषे अदण्डव्यावृत्तताज्ञानमपि व्यावृत्तत्वमपि ज्ञायते इति ब्रूमः। यत्र विशिष्टज्ञानसामग्री नास्ति तत्र निर्विकल्पकम्। एवञ्च विशिष्टज्ञानसामग्री विशेषणेन विशेष्येण च सन्निकर्षादिरूपा सामग्री यत्र वर्तते तादृशस्थले सविकल्पकं ज्ञानं। यत्र तु विशेषणविशेष्याभ्यां विशेषणज्ञानयोः सामग्री यत्र नास्ति तत्र तु निर्विकल्पकज्ञानमिति भेदः। विशिष्टज्ञानसामग्री यत्र नास्ति तत्र निर्विकल्पकं। ज्ञानकरणजन्ये सर्वत्र विशेषणज्ञानजन्यत्वात् न तदिति। इदं तु प्रत्यक्षस्थले एव निर्विकल्पकं सविकल्पकमिति ज्ञानभेदः अङ्गीक्रियते। प्रत्यक्षातिरिक्तज्ञानानि सर्वाण्यपि ज्ञानकरणकानि। ज्ञान अकरणकं ज्ञानं प्रत्यक्षं, ज्ञानकरणकं ज्ञानं परोक्षमिति विभागः। प्रत्यक्षं प्रति इन्द्रियं करणम्, इन्द्रियज्ञानं न करणम्, इन्द्रियमेव करणम्। अतः ज्ञानं करणं न भवति यस्य ज्ञानस्य, तत् प्रत्यक्षम्। अनिमित्यादौ तु व्याप्तिज्ञानं करणं, शाब्दबोधे पदज्ञानं करणम्, उपमितौ सादृश्यज्ञानं करणम्। अतः ज्ञानकरणकानि ज्ञानानि अनिमित्यादीनि। प्रत्यक्षं तु ज्ञान अकरणकं ज्ञानं भवति। तत्र ज्ञानरूपकरणात् यानि ज्ञानानि जायन्ते अनिमित्यादीनि, तत्र सर्वत्र विशेषणज्ञानजन्यत्वम् अस्ति इति कृत्वा तत्सर्वं निर्विकल्पकं न सविकल्पकमेव भवति। ज्ञानकरणकानि ज्ञानानि सर्वाण्यपि विशेषणज्ञानजन्यत्वात् सविकल्पकानि भवन्ति। निर्विकल्पकं तु विशेषणज्ञानजन्यं न, किन्तु इन्द्रियजन्यं।
अतः इन्द्रियजन्यत्वात् निर्विकल्पकस्य ज्ञानजन्यत्वं नास्ति इति कृत्वा इदं निर्विकल्पकमिति अङ्गीक्रियते। ज्ञानकरणजन्ये सर्वत्र विशेषज्ञानजन्यत्वात् न तत् न निर्विकल्पकम्। एतावता इदं ज्ञातव्यं भवति, निर्विकल्पकात् सविकल्पकं ज्ञानं ज्ञायते, परन्तु निर्विकल्पकं सविकल्पकस्य करणं भवति किल, अतः ज्ञानकरणकत्वात् सविकल्पकमपि कथं वा इदं निर्विकल्पं कुतो न भवति इति चेत् तत्र विशेषः इन्द्रियात् प्रथमतः निर्विकल्पकं तदनन्तरं सविकल्पकं जायते। अत्र सविकल्पकं प्रति इन्द्रियं निर्विकल्पकद्वारा करणं भवति। इदानीं का शङ्का इत्युक्ते प्रत्यक्षमपि ज्ञानकरणकमेव, सविकल्पकप्रत्यक्षस्य निर्विकल्पकज्ञानजन्यत्वात् इति शङ्का। यद्यपि निर्विकल्पकजन्यत्वमस्ति सविकल्पकस्य, निर्विकल्पककरणकत्वं नास्ति। करणं नाम व्यापारद्वारा यत् कारणं तदेव करणं, निर्विकल्पकं तु साक्षात् सविकल्पस्य कारणम्। इन्द्रियं तु निर्विकल्पकद्वारा सविकल्पकस्य कारणम्। अतः ज्ञान अकरणकं ज्ञानं भवति सविकल्पकं। ज्ञान अकरणके ज्ञाने तु पूर्वं निर्विकल्पकज्ञानम् आवश्यकं। ज्ञानकरणकेषु अनिमित्यादिषु निर्विकल्पकज्ञानं नावश्यकमिति विभागः। तदेव यत्र विशिष्टज्ञानसामग्री नास्ति तत्र निर्विकल्पकं ज्ञानं जायते। ज्ञानकरणजन्ये सर्वत्र विशेषज्ञानजन्यत्वात् न तत् नाम न निर्विकल्पकमिति प्रत्यक्षमेव एतत् इति। एवञ्च निर्विकल्पकं प्रत्यक्षमेव भवति। इदं यतः विशिष्टज्ञानसामग्री अत्र नास्ति, ज्ञानकरणजन्यञ्च न भवति, इन्द्रियजन्यम्, अतः निर्विकल्पकमपि प्रत्यक्षमेव इति। अत एव अभावे न निर्विकल्पकम्। एतदुपरि काचन शङ्का, अभावविषयकप्रत्यक्षं जायते किल, भूतलं घटाभाववत् इति ज्ञानं, तदपि विशिष्टबुद्धिरेव। घटाभावविशिष्टं भूतलमिति ज्ञानं विशिष्टबुद्धौ विषयज्ञानस्य कारणत्वात् विषयज्ञानं निर्विकल्पकमित्युक्ते घटाभावविषयकं ज्ञानं निर्विकल्पकं वा इति शङ्का। इदानीं घटाभावविषयकं तु न निर्विकल्पकं, घटाभावत्व विशिष्ट घटाभावविषयकं। घटाभावः इत्युक्ते घटाभावत्ववान् यः घटाभावः इति किल अर्थः। अतः घटाभावविषयकं ज्ञानं सविकल्पकम्। इदानीम् अभावप्रत्यक्षस्थले अभावस्य यत् प्रत्यक्षं भवति तत् सप्रकारकम्, अभावत्वप्रकारकं, न तु निर्विकल्पकम्। तद्बुद्धौ प्रतियोग्यधिकरणज्ञानयोः करणत्वेन तदुभयविशिष्टज्ञानसामग्री नियमात् अभावबुद्धौ प्रतियोगिज्ञानमपि कारणम्, अधिकरणज्ञानमपि कारणम्। घटाभावस्य अधिकरणं भूतलं, घटाभावस्य प्रतियोगी घटः, अधिकरणं भूतलं, प्रतियोगिनं घटञ्च यः न जानाति सः भूतलं घटाभाववति इति न जानाति। एवञ्च अभावप्रत्यक्षं प्रति प्रतियोग्यधिकरणज्ञानयोः कारणत्वेन तदुभयविशिष्टज्ञानसामग्री नियमात् प्रतियोगिविशिष्टः अधिकरणविशिष्टस्य अभावः ज्ञायते इति वक्तव्यम्। अतः अत्र विशिष्टज्ञानसामग्री एव तत्र वर्तते इति कृत्वा निर्विकल्पकज्ञानं तत्र नैव भवति। यद्यभावेन निर्विकल्पकं, यदि अभावे निर्विकल्पकं ज्ञानं यदि न भवति तदा घटाभावोद्भूतलम् इति ज्ञानं न स्यात्। घटाभावोद्भूतलमिति ज्ञानं तु विशेषणज्ञानजन्यं, घटाभावः विशेषणं किल, घटाभावरूपविशेषणज्ञानजन्यत्वात् विशेषणज्ञानं निर्विकल्पकमिति भवता स्वीकृतत्वात् घटाभावज्ञानमपि निर्विकल्पकमेव वक्तव्यम्। अतः अभावे निर्विकल्पकं न भवति इति कथं भवता उच्यते इति शङ्का।
तत्र वदति विषयज्ञानं विना तदभावात् नाम अभावज्ञानाभावात् भावे वा घटाभावोद्भूतलमिति विशिष्टज्ञानस्य विषयणभूतघटाभावज्ञानं विना अभावात् तत्रापि घटाभावरूपविषयणज्ञानं स्वीकरणीयं तत् निर्विकल्पकमेव इति शङ्का तत्र वदति तद् भावे वा न निर्विकल्पकसिद्धिः विशिष्टज्ञानत्वस्य तत्रैव विचारात् घटाभावविषयकं ज्ञानं घटाभावत्व विशिष्टविषयकं ज्ञानं तत्र तु निर्विकल्पकत्वं नास्ति अतः कथं भवता विषयज्ञानं सर्वमपि निर्विकल्पकमिति कथं वक्तुं शक्यते इति चेन्न तत्रापि घटाभावविशेषणकं ज्ञानं न यदि भूतलं घटाभाववत् इति घटाभावः विशेषणं भूतलं विशेष्यञ्च तस्मिन् ज्ञाने भासते इति यद्युच्यते तर्हि घटाभावनिर्विकल्पकम् अङ्गीकरणीयं भवेत् विशिष्टबुद्धौ विशेषणज्ञानस्य कारणत्वात् परन्तु भूतले घटो नास्ति इति घटाभावः विशेष्यः भूतलं विशेषणं तथैव प्रत्यक्षस्य आकारः अभावप्रत्यक्षस्य आकारस्तु भूतले घटो नास्ति घटाभावः भूतलवृत्तिः इत्येवं घटाभावविशेष्यकं ज्ञानं तत् भूतलविशेषणकं घटाभावविशेष्यकं ज्ञानं तत् तदा च प्रथमं भूतले घटो नास्ति इति बुद्धिरेव जायते अभावविशेष्यकबुद्धिरेव जायते तत्र भूतलं विशेषणम् अभावो विशेष्यः विशेष्यज्ञानञ्च न कारणं विशिष्टबुद्धौ विशेष्यज्ञानं कारणं न भवति तथा च तत्र अभावज्ञानस्य कारणत्वाभावात् अभावविषयकं निर्विकल्पकं न भवति इत्यर्थः पश्चात् भूतलविशेष्यं घटाभाववृत्ति ज्ञानं प्रथमतः भूतले घटाभावः इति घटाभावविशेष्यकभूतलविशेषणकज्ञानं प्रथमतः तदनन्तरमेव भूतलं घटाभाववत् इति भूतलविशेष्यकघटाभावप्रकारकज्ञानं जायते यदि आदौ घटाभावज्ञानं भवेत् तदानीमेव निर्विकल्पकज्ञानम् आवश्यकं भवेत् इति एतावता सिद्धम् अभावविषयकज्ञानं निर्विकल्पकं भवितुं नार्हति इति उक्तं कुतः इत्युक्ते अभावबुद्धौ प्रतियोग्यधिकरणज्ञानयोः कारणत्वेन प्रतियोगिविषयकज्ञानसामग्री अधिकरणविषयकज्ञानसामग्री च वर्तते इति कृत्वा प्रतियोग्यधिकरणविशिष्टते एव अभावः भासते इति निर्विशेषणक अभावज्ञानरूपं निर्विकल्पकज्ञानं न भवति इति पूर्वमुक्तं तदनन्तरं यदि अभावे निर्विकल्पकं न स्यात् घटाभावोद्भूतलमिति ज्ञानमेव न स्यात् तत्र घटाभावस्य विशेषणत्वात् विशेषणज्ञानं विना विशिष्टबुद्धिर्न भवति अतः विशेषणज्ञानम् अङ्गीकरणीयं तर्हि अभावज्ञानम् अङ्गीक्रियते चेत् तर्हि निर्विकल्पकं न सिद्ध्येत् कुतः अभावज्ञानस्य विशिष्टविषयकत्वात् अभावत्वविशिष्टविषयकत्वात् अथवा प्रतियोग्यधिकरण उभयविशिष्टविषयकत्वात् एवञ्च विषयणज्ञानजन्यत्वरूपसाध्याभाववति विशिष्टज्ञानत्वस्य अभावविषयकज्ञाने सत्त्वेन व्यभिचारात् निर्विकल्पकं न सिद्ध्यति इति शङ्कायां तत्र प्रथमतः भूतले घटो नास्ति इति बुद्धिर्जायते तत्र भूतलं विशेषणम् अभावो विशेष्यः तदनन्तरं भूतलं घटाभावो इति ज्ञानं जायते तादृशज्ञाने च अभावज्ञानं नैव कारणं विशिष्टबुद्धौ विशेषणज्ञानमेव कारणं विशेष्यज्ञानं न कारणम् अभावस्तु विशेष्यः भवति इति कृत्वा तज्ज्ञानस्य कारणत्वं नास्ति यदि कारणत्वं स्यात् तदेव पूर्वोक्तव्यभिचाररूपदोषो भवेदिति उक्तं ननु इन्द्रियसम्बद्धविशेषणतया अभावो गृह्यते इत्युक्तम् अतः कथं स विशेष्यः इति चेत् तदुपरि वदति अभावः विशेष्यतया एव भासते प्रथमतः इति उक्तं तत् कथं
अभावः कथं भासते इत्युक्ते इन्द्रियसम्बद्धविशेषणतारूपसन्निकर्षेण भासते इति पूर्वमेतैः सन्निकर्षवादे उक्तम्। अत्र इन्द्रियसम्बद्धं भूतलं तद्विशेषणत्वं घटाभावे वर्तते। अतः इन्द्रियसम्बद्धविशेषणतारूपसन्निकर्षेण अभावो भासते इति भवतैव पूर्वमुक्तं। यदि अभावः विशेष्यतया भासते तर्हि इन्द्रियसम्बद्धविशेषणत्वं तस्य नास्ति, इन्द्रियसम्बद्धविशेष्यत्वमेव वर्तते। तथा विशेषणतया गृह्यते इति पूर्वग्रन्थविरोधो जायते इति शङ्का तत्र वर्तते। भूतलविशेषणतया स्वभावप्रत्यासत्या गृह्यते इति तदर्थः। इन्द्रियसम्बद्धविशेषणता नाम स्वरूपसम्बन्धः इत्यर्थः। विशेष्यविशेषणभावः स्वरूपसम्बन्धरूपः। इदानीं घटाभावप्रत्यक्षं प्रति इन्द्रियसम्बद्धेन साकम् अभावस्य स्वरूपसम्बन्धः वर्तते किल, सः स्वरूपसम्बन्धसन्निकर्षः इत्यभिप्रायेण इन्द्रियसम्बद्धविशेषणतया भासते इत्युक्तं, न तु विशेषणतयैव अभावो भासते इति न इत्यर्थः। न तु अभावस्य विशेषणतया भानमिति। अत एव वायौ रूपाभावः इति प्रतीतेः साक्षरत्वम् उक्तमाचार्यैः। इदानीं वायुरूपं नास्ति, परन्तु वायुः रूपाभाववान् इति ज्ञानं भवति। तत्र वायुः रूपाभाववान् इति ज्ञानं चाक्षुषं न भवति, किन्तु वायौ रूपाभावः इति ज्ञानं चाक्षुषं भवति इति उक्तम्। कथमिति चेत् वायुः इन्द्रिय अयोग्यः, इन्द्रियेण ग्रहीतुं चक्षुरिन्द्रियेण ग्रहीतुं न शक्यते। वायुः स्पर्शानुमेयः इति येषां सिद्धान्तः। अनुमेयस्य वायोः प्रत्यक्षयोग्यता नास्ति, चक्षुर्योग्यता नास्ति। अथापि वायोरूपाभावः इति प्रत्यक्षं चाक्षुषं प्रत्यक्षम् इति उक्तं। तत् कथम् उक्तम् इति चेत् तत्र वायुः रूपाभाववान् इति प्रत्यक्षं न भवति, वायोः रूपाभावः इति प्रत्यक्षं भवति। अनयोः को भेदः इत्युक्ते वायुः रूपाभाववान् इति प्रत्यक्षे वायुः विशेष्यः, रूपाभावः विशेषणम्। अत्र विशेष्यस्य इन्द्रिययोग्यता आवश्यकी। विशेषस्य वायोः चक्षुरिन्द्रियेण ग्रहणयोग्यता नास्ति इति कृत्वा वायुविशेष्यप्रत्यक्षं न भवति। वायौ रूपाभावः इति प्रत्यक्षे तु रूपाभावः विशेष्यः, तस्य तु चक्षुरिन्द्रिययोग्यता वर्तते। एवञ्च विशेष्यस्य योग्यतायां सत्यां विशेषणस्य अयोग्यत्वेपि प्रत्यक्षं भवितुमर्हति। विशेष्यस्य अयोग्यत्वे विशेषणस्य योग्यत्वे प्रत्यक्षं न भवति इति उक्तम् आचार्यैः। एवञ्च अयोग्यविशेष्य इन्द्रियस्य असामर्थ्यात् इदानीं वायोरूपाभावः इति प्रत्यक्षं भवति इति यतः आचार्यैः उदयनाचार्यैरुक्तं, तेन ज्ञायते इन्द्रियसम्बद्धविशेषणता न सन्निकर्षः। इन्द्रियसम्बद्धेन साकं स्वरूपसम्बन्धः सन्निकर्षः इति अभिप्रायेणैव तैः तथा उक्तमस्ति। ज्ञानत्वे च निर्विकल्पकं विषयविशिष्टत्वांशे सविकल्पकमपि। इदानीं ज्ञानं वर्तते किल, इदं ज्ञानं ज्ञानत्वांशे निर्विकल्पकं विषयविशिष्टत्वांशे सविकल्पकमपि। ज्ञानानन्तरम् अनुव्यवसायप्रत्यक्षं जायते। इदानीम् अत्र श्रूयताम्, अयं घटः इति ज्ञानं प्रथमतः, तदनन्तरं घटमहं जानामि इति अनुव्यवसायः। अतः अनुव्यवसाये ज्ञानत्वं भासते किल, अत्र ज्ञानत्वविषये अनुव्यवसायः निर्विकल्पकः। ज्ञानत्वांशे अन्यस्य प्रकारस्य अभानात्। विषयविशिष्टत्वांशे ज्ञाने एव घटविशिष्टत्वमिति कश्चन धर्मः वर्तते। घटमहं जानामि इत्यत्र ज्ञाने घटविशिष्टत्वमस्ति, ज्ञानत्वमस्ति। ज्ञानत्वांशे निर्विकल्पकं, विषयविशिष्टत्वांशे सविकल्पकम् इति सिद्धान्तः। विषये